ॐ श्रीगुरुभ्यो नमः हरिः ॐ इन्द्रोमदाय मदाजेन्द्रगिन्द्रो मदाय वावृधे ववृध येन्द्रगिन्द्रो मदाय वावृधे मदाय वावृधे ववृधे मदाय वावृधे शवासे शवासे ववृधे मदाय वावृधे शवासे वावृधे शवासे शवासे ववृधे वावृधे शवासे वृत्रः वृत्रः शवासे ववृधे वावृधे शवासे वृत्रः वृध इति ववृधे शवासे वृत्रः वृत्रः शवासे शवासे वृत्रः नृभर नृभर वृत्रः शवासे शवासे वृत्रः नृभिः वृत्रः नृभर नृभर वृत्रः वृत्रः नृभिः वृत्रहेति वृत्राः नृभिः तमिदित्तन्तमिन्महत्सो महत्स्वित्तन्तमिन्महत्सो इन्महत्सो महत्स्विदिन्महत्स्वादिष्वादिशो महत्स्विदिन्महत्स्वादिशो महत्स्वादिष्वादिशो महत्सो महत्स्वादिशोतोतादिशो महत्सो महत्स्वादिशूता महत्स्विति महतस्सो आदिशूतोदादिष्वादिशूतेमी मुतादिष्वादिशूते उतेमी मुतोतिमिभ्येर्भा इमुतोतेमर्भे इमर्भेर्भा इमीमर्भे हवामहे हवामहेर्भा इमीमर्भे हवामहे अर्भे हवामहे हवामहेर्भेर्भे हवामहे ससः हवामहेर्भे भे हवामहे सः हवामहे ससः हवामहे हवामहे सवाजे एषु सः हवामहे हवामहे सवाजे एषु वाजे एषु वाजे एषु सवाजे एषु प्रवाजे एषु सवाजे एषु वाजे एषु प्रवाजे एषु वाजे एषु प्रणो नः प्रवाजे एषु वाजे एषु प्रणाः प्रणो नः प्रणो विशद विशन्नः प्रणो विशत् नो विशद विशन्नो नो विशत् अविशदित्याविशत् असिः ह्यस्य सिः वीरवीरह्यस्य सिः वीरा हिवीरवीरहि हिवीरसेन्यस्येन्यो वीरहि वीरसेन्याः वीरसेन्यस्येन्यो वीरवीरसेन्यो अस्ति सेन्यो वीरवीरसेन्योऽसि सेन्यस्येन्योऽसि नस्येन्योऽसि भूरि असि भूरि भूरिगस्यसि भूरि पराददिः पराददिर्भूरिगस्यसि भूरि पराददिः भूरि पराददिः पराददिर्भूरि भूरि पराददिः पराददिरिति पराददिः असि दभ्रस्य दभ्रस्यासति दभ्रस्याचिच्चिद्दभ्रस्यासि दभ्रस्याचित् दभ्रस्याचिच्चिद्दभ्रस्यादभ्रस्याचिद्वृथो वृतश्चिद्दभ्रस्यादभ्रस्याचिद्वृतः चिद्वृथो वृतश्चिच्चिद्वृथो गजामानाग गजामानाग वृतश्चिच्चिद्वृथो गजामानाय वृथो गजामानाग गजामानाग वृथो वृथो गजामानाग शिक्षत शिक्षसि गजामानाग वृथो गजामानाग शिक्षसि गजामानाग शिक्षत शिक्षसि गजामानाग गजामानाग शिक्षसि सुन्वते सुन्वते शिक्षसि गजामानाग गजामानाग शिक्षसि सुन्वते शिक्षसि सुन्वते सुन्वते शिक्षत शिक्षत सुन्वते भूरि भूरि सुन्वते शिक्षत शिक्षत सुन्वते भूरि सुन्वते भूरि भूरि सुन्वते सुन्वते भूरि ते भूरि सुन्वते सुन्वते भूरि ते भूरि भूरि ते वसु वसु ते भूरि भूरि ते वसु ते वसु वस्विति वसो यदुदीरात उदीराते गद्यदुदीरात आजया आजया उदीराते गद्यदुदीरात आजयाः उदीरात आजया आजया उदीरात उदीरात आजयो तृष्णवे तृष्णवा आजया उदीरात उदीरात आजयो तृष्णवे उदीरात गित्युत ईराते आजगो तृष्णवे तृष्णवा आजगा आजगो तृष्णवे धीगते धीगते तृष्णवा आजगा आजगो तृष्णवे धीगते तृष्णवे धीगते धीगते तृष्णवे तृष्णवे धीगते धना धना धीगते तृष्णवे तृष्णवे धीगते धना धीगते धना धना धीगते धीगते धना धनेति धना युक्ष्वामदच्युता आमदच्युता युक्ष युक्ष्वामदच्युता हरि हरि मदच्युता युक्ष युक्ष्वामदच्युता हरि मदच्युता हरि हरि मदच्युता मदच्युता हरि कंकं हरि मदच्युता मदच्युता हरि कं मदच्युतेति मदच्युता हरि कंकं हरि हरि कं हनो हनः कं हरि हरि कं हनाः हरि इति हरि कं हनो हनः कंकं हनः कंकं हनः कंकं हनः कं हनः कंकं हनो हनः कं वसौ वसौ कं हनो हनः कं वसौ
कं वसौ वसौ कं वसौ दधो दधो वसौ कं वसौ दधः वसौ दधो दधो वसौ वसौ दधोऽस्मानस्मान् दधो वसौ वसौ दधोऽस्मान् दधोऽस्मानस्मान् दधो दधोऽस्मान् इन्द्रेन्द्रास्मान् दधो दधोऽस्मान् इन्द्र अस्मान् इन्द्रेन्द्रास्मानस्मान् इन्द्रवसौ वसाविन्द्रास्मानस्मान् इन्द्रवसौ इन्द्रवसौ वसाविन्द्रेन्द्रवसौ दधो दधो वसाविन्द्रेन्द्रवसौ दधः वसौ दधो दधो वसौ वसौ दधः अथ इति दधः कृत्वा महान् महान् कृत्वा कृत्वा महा अनुष्वधमानुस्वधं महान् कृत्वा कृत्वा महान् अनुष्वधम् महान् अनुष्वधमानुस्वधं महान् महान् अनुष्वधं भीमो भीमो अनुस्वधं महान् अनुष्वधं धीमः अनुष्वधं भीमो भीमो अनुस्वधमानुष्वधं धीम आवा वृधे ववृधा भीमो अनुस्वधमानुष्वधं धीम आवा वृधे अनुस्वधमित्यानुस्वधं भीम आवावृते ववृथा भीमो भीम आवावृते शवः शवो ववृथा भीमो भीम आवावृते शवाः आवावृते वावृते शवः शवो ववृते वावृते शवाः ववृथ इति ववृथे शवगति शवाः श्रिगरेश्वरेश्व श्रिगे श्रिगरेश्व ऊपाकयो रूपाकयोर्विश्व श्रिगे श्रिगरेश्व ऊपाकयोः ऋष्व ऊपाकयोरुपाकयोर्विश्व ऋष्व ऊपाकयोर्निन्योपाकयोर्विश्व ऋष्व ऊपाकयोर्नि उपाकयोर्निन्योपाकयोरुपाकयोर्निशिप्री शिप्रीन्योपाकयोरुपाकयोर्निशिप्री निशिप्री शिप्रीन्निशिप्री हरिवान् हरिवान् शिप्रीन्निशिप्री हरिवान् शिप्री हरिवान् हरिवान् शिप्री शिप्री हरिवान् दधे दधे हरिवान् शिप्री हरिवान् दधे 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 हरिवान् हरिवान् दधे हस्तायोर्हस्तागोर् दधे हरिवान् दधे हस्तायोः हरिवानिति हरिवान् हस्तागोर् दधे दधे हस्तायोर्वज्रं वज्रं हस्तागोर् दधे दधे हस्तायोर्वज्रं हस्तायोर्वज्रं वज्रं हस्तायोर्हस्तागोर्वज्रामागसमागसं हस्तायोर्हस्तायोर्वज्रामागसं वज्रामागसमागसं वज्रं वज्रामागसम् आगसमित्या आगसम् आपप्रो पप्रावापप्रो पार्थिवं पार्थिवं पप्रावापप्रो पार्थिवं पप्रो पार्थिवं पार्थिवं पप्रो पप्रो पार्थिवं रजो रजः पार्थिवं पप्रो पप्रो पार्थिवं रजाः पार्थिवं रजो रजः पार्थिवं पार्थिवं रजो बद्भदे बद्भदे रजः पार्थिवं पार्थिवं रजो बद्भदे रजो बद्भदे बद्भदे रजो रजो बद्भदे रोचना रोचना बद्भदे रजो रजो बद्भदे रोचना बद्भदे रोचना रोचना बद्भदे बद्भदे रोचना दिवि दिवि रोचना बद्भदे बद्भदे रोचना दिवि रोचना रोचना दिवि दिविति दिवि नत्वावान् त्वावान्न नत्वावाङ् इन्द्रेन्द्र त्वावान्न नत्वावाङ् इन्द्र त्वावाङ् इन्द्रेन्द्र त्वावान् त्वावाङ् इन्द्रकः क इन्द्र त्वावान् त्वावाङ् इन्द्रकः इन्द्रनिति त्वावान् इन्द्रकः क इन्द्रेन्द्र कश्चन चनक इन्द्रेन्द्र कश्चन कश्चन चनकः कश्चन नन चनकः कश्चन न चनन न चन चनन जातो जातो न चन चनन जातः न जातो जातो न जातो न जातो न तो न जातो न जातो न जातो जातो न जानिष्यते जनिष्यते न जातो जातो न जानिष्यते न जानिष्यते जनिष्यते न जानिष्यते तति जनिष्यते न जानिष्यतेति जनिष्यते तति जनिष्यते जनिष्यते विश्वं विश्वमति जनिष्यते जनिष्यते विश्वम् अति विश्वं विश्वमत्यति विश्वं दवक्षित ववक्षित विश्वमत्यति विश्वं दवक्षिता विश्वं दवक्षित ववक्षित विश्वं विश्वं दवक्षिता अवक्षिथेति ववक्षिता यो अर्यः हरिः ओम्।